वेङ्कटेशं स्मरामि यत्र योगेश्वर कृष्णो यत्र भाद्रो धनुर्धरः तत्र श्रीविजयोर्भवद्रुवाणे द्रवधर्मः स्मृते सकलकल्याणभाजनं यत्र जायते पुरुषस्तमजं नित्यं प्रजां शरणं हरिं सर्वदा सर्वकार्येषु नाशतेषाममङ्गलम् येषामृतेस्तो भगवान् मङ्गलायतनं हरिः लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः तेषामिन्दीवर्ष्यामो हृदयस्थो जनार्दनः आपदामभर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं सुमुखश्चैकदन्तश्च कपिलो वैकर्णिका लम्बोदरश्च विकटो विघ्नराशोकणादिव भूमकेतुर्गणाध्यक्षो वारचन्द्रोजारणः वक्रतुण्डशूर्पकर्णो हेरम्बस्कन्दपूर्वज षोडशैतानि नामानि अपणे सुनियादपे विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य प्रजायते शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये अभेप्रसादसिद्ध्यर्थं पूजितो यस्सुरासुरैः सर्वविघ्नहरस्तस्मै श्रीमन्महागणाधिपतये नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसाधिके शरण्ये त्र्यंबिके गौरी नारायणी नमोस्तुते अंदर ఈ విధంగా అంజలి ముద్ర వేస్తూ ఓం శ్రీ లక్ష్మి వేదన పదకరు ఉండాలి ఓం శ్రీ లక్ష్మీ నారాయణాభ్య నమః ఉమామహేశ్వరాభ్య నమః వాణీహిరణ్యగర్భాభ్య నమః శజే పురంధరాభ్య నమః అరుంధతీ వశిష్టాభ్య నమః శ్రీ సీతారామాభ్య నమః గృహదేవత మీ ఇంటి దేవుని స్మరణ చేసుకోండి గృహదేవతాభ్య నమః इष्टदेवताभ्यो नमः स्थानदेवता महाकाली महालक्ष्मी महासरस्वती जगन्नाथरुविरेणुकाय नमदेवी नमः ललितापरापटारिकाय नमः स्थानदेवता उत्सवदेवता श्री वरसिद्धिविनायक स्वामी देवताभ्यो नमः नवग्रहमण्डलदेवताभ्यो नमः एतत् कर्म अनुष्ठानदेवता श्री गौरी